श्री स्वामी समर्थ जय जय स्वामी समर्थ ओम श्रीम नम नमस्कार मंडळी मी प्रदीप कुलकर्णी मराठी नवीन वर्षाच्या गुढीपाडव्याच्या आपल्या सर्वांना मनपूर्वक शुभेच्छा गुढीपाडव्याच्या पावन मुहूर्तावर आपल्या घरामध्ये माता लक्ष्मी स्थिर होण्यासाठी आपल्या घरामध्ये पैशांची आवक वाढण्यासाठी आपल्या सर्वांना एक मंत्र साधना पठन करायची आहे गुढीपाडव्याच्या दिवशी संकल्प करून किंवा संकल्प न करता हा मंत्र आपण मनोभावी पठन करा आपली परिस्थिती सुधारल्याशिवाय राहणार नाही चला मन्त्रपठन करूया ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम ग्रहे धनपुरय चिन्तामतूरय स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम ग्रहे धनपुरय चिन्तामतूरय स्वाहा ं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतूरे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे ं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतूरे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुर चिन्तामतूरे स्वाहा ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे स्वाहा ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुर चिन्तामतुरे स्वाहा ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम स्वाहा ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम स्वाहा ं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतूरस्वाहा हं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम ं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतूरै स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम ं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतूरै स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे ं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतूरै स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे ं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुर चिन्तामतूरे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे स्वाहा ं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुर चिन्तामतुरे स्वाहा हं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरचिन्तामतुरे स्वाहा हं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरचिन्तामतुर स्वाहा ं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतूरे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे स्वाहा ं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुर चिन्तामतूरे स्वाहा हं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुर चिन्तामतुरै स्वाहा हं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरचिन्तामतुर स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुर चिन्तामतूरे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुर स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरचिन्तामतुरे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतुरे स्वाहा ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम स्वाहा ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम ं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतुरे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतूरै स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतूरै स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय स्वाहा ं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतुरे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे स्वाहा धनपुरचिन्तामतुरस्वाहां ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय स्वाहा ं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतूरे स्वाहा हं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरचिन्तामतुरस्वाहा हं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतूरे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतूर स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतुरे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुर चिन्तामतुरै स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुर चिन्तामतुरे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरचिन्तामतुरे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरचिन्तामतुरे स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतुरे स्वाहा ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम ं ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम धनपूरे धनपुरय चिन्तामतूरस्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय चिन्तामतूरै स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरचिन्तामतुरै स्वाहा ॐ ह्रीं श्रीं क्रीं क्लीं श्रीं लक्ष्मी मम गृहे धनपुरय स्वाहा